शुक्लं वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नोपशान्तये। शान्ताकारं भुजनशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। कानने नरसिंहच्च पावके जलशायिनम्। कानने नरसिंहच्च पावके जलशायिनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। गमने वामनं चैव सर्वकार्येषु माधवम्। गमने वामनं चैव सर्वकार्येषु माधवम्। षोडशैतानि नमामि पात्रवृत्ताय यः पठेत्। षोडशैतानि नमामि पात्रवृत्ताय यः पठेत्। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्। शुक्लं वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नोपशान्तये। शान्ताकारं भुजनशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। नारायणं तन्युत्यागे। श्रीधरं प्रियसङ्गमे नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्नेश्वर गोविन्दं सङ्कटे मधुसूदनम् दुःस्वप्नेश्वर गोविन्दं सङ्कटे मधुसूदनम्। कानने नरसिंहच्च पावके जलशायिनम् कानने नरसिंहच्च पावके जलशायिनम् जलमध्ये वरहं च पर्वते रघुनन्दनम् जलमध्ये वरहं च पर्वते रघुनन्दनम् गमने वामनं चैव सर्वकार्येषु माधवम् गमने वामनं चैव सर्वकार्येषु माधवम्। षोडशैतानि नमामि पात्रवृत्ताय यः पठेत् षोडशैतानि नमानि पात्रवृत्ताय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते सर्वपापविनिर्मुक्तो विष्णुलोके महीयते सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्। शुक्लं वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वविघ्नोपशान्तये। शान्ताकारं भुजनशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम् औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम् नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्नेश्वर गोविन्दं सङ्कटे मधुसूदनम् दुःस्वप्नेश्वर गोविन्दं सङ्कटे मधुसूदनम्। कानने नरसिंहच्च पावके जलशायिनम् कानने नरसिंहच्च पावके जलशायिनम् जलमध्ये वरहं च पर्वते रघुनन्दनम् जलमध्ये वरहं च पर्वते रघुनन्दनम् गमने वामनं चैव सर्वकार्येषु माधवम् गमने वामनं चैव सर्वकार्येषु माधवम्। षोडशैतानि नमामि पात्रवृत्ताय यः पठेत् षोडशैतानि नमानि पात्रवृत्ताय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते सर्वपापविनिर्मुक्तो विष्णुलोके महीयते सर्वपापविनिर्मुक्तो। विष्णुलोके महीयते। इति श्रीविष्णुं षोडशानामस्तोत्रं सम्पूर्णम्। इति श्रीविष्णुं षोडशानामस्तोत्रं सम्पूर्णम्। शुक्लं वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नोपशान्तये। शान्ताकारं भुजनशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। कानने नरसिंहच्च पावके जलशायिनम्। कानने नरसिंहच्च पावके जलशायिनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। गमने वामनं चैव सर्वकार्येषु माधवम्। गमने वामनं चैव सर्वकार्येषु माधवम्। षोडशैतानि नमामि पात्रवृत्ताय यः पठेत्। षोडशैतानि नमानि पात्रवृत्ताय यः पठेत्। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। इति श्रीविष्णुं षोडशानामस्तोत्रं सम्पूर्णम्। इति श्रीविष्णुं षोडशानामस्तोत्रं सम्पूर्णम्। शुक्लं वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नोपशान्तये। शान्ताकारं भुजनशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। कानने नरसिंहच्च पावके जलशायिनम्। कानने नरसिंहच्च पावके जलशायिनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। गमने वामनं चैव सर्वकार्येषु माधवम्। गमने वामनं चैव सर्वकार्येषु माधवम्। षोडशैतानि नमामि पात्रवृत्ताय यः पठेत्। षोडशैतानि नमामि पात्रवृत्ताय यः पठेत्। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्। शुक्लं वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नोपशान्तये। शान्ताकारं भुजनशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। औषधे चिन्तयेद्विष्णुं भोजने च जनार्दनम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। शयने पद्मनाभं च विवाहे च प्रजापतिम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम्। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। नारायणं तन्युत्यागे श्रीधरं प्रियसङ्गमे। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। दुःस्वप्ने स्वरगोविन्दं सङ्कटे मधुसूदनम्। कानने नरसिंहच्च पावके जलशायिनम्। कानने नरसिंहच्च पावके जलशायिनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। जलमध्ये वरहं च पर्वते रघुनन्दनम्। गमने वामनं चैव सर्वकार्येषु माधवम्। गमने वामनं चैव सर्वकार्येषु माधवम्। षोडशैतानि नमामि। पात्ररुत्थाय यः पठेत् षोडशैतानि नमानि। पात्ररुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्। इति श्रीविष्णुं षोडशनामस्तोत्रं सम्पूर्णम्।